पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम् पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम्